वक्रतुण्डाय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ते प्रचोदयात्। हरिः ओम गणाम्बिकायै च विद्महे कर्मसिद्धये च धीमहि तन्नो गौर्यै प्रचोदयात्। हरिः ओम कात्यायन्यै च विद्महे कन्याकुमारी च धीमहि तन्नो दुर्गे प्रचोदयात्। हरिः ओम तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात्। श्रीवन्दिकामकुलचम्पदपाटलाब्जे पुण्यागजातगर्वेरनसारभूतवै मेल्वा प्रवाल तुलसीदलमञ्जरीरे सम्बोधयामि जगदीश्वर मे प्रसीद। नानासुगन्धपुष्पाणि यदा कालोद्भवानि च पुष्पाञ्जलिर्मया दत्त गृहाण परमेश्वरी मंत्रपुष्पाञ्जलिं समर्पयामि। पुनः